ओ जनयस्य पिता शृणोतु अस्माकं पुत्रः तु आलोक विद्यालये गतवान् सः कदा आगच्छसि तस्य बहु स्मरणम् आगच्छति प्रिये आगच्छति चिन्ता न करोतु भवती अपि बहु मां चिडयति सः मार्गे अस्ति तदा अहं दूरवाणी करोमि न तदा किं वदति माता मम नाम जनयः भवत्याः नाम किं मम पुत्रः तु विद्वान् भविष्यति विद्वान् भवान् तु डोड् अस्ति डोड् होशियार किन्तु न करोतु अत्र भजनं पश्यन्ति रे पुत्र कदा आगमिष्यसि पाठनं संस्कृतेन पाठनं ओ मम पुत्र आगच्छतु ओ मम पुत्र उपविशतु मम पुत्र उपविशतु आलोक विद्यालये किं कृतवान् अरे माता तत्र बहु आनन्दं माता भवती जानाति तत्र बहु सम्यक् संस्कारं पाठयति संस्कृत भाषायां महत्त्वम् अपि जानामि आलोक विद्यालये किं पठितवान् तत्र सर्वे जनाः संस्कृतेन वदति अस्तु बहु उत्तमं भोजनपदार्थस्य नाम वदतु रोटिका ओदनं पूप सूपं शाकं मिष्टान्नम् अस्तु बहु उत्तमं तत्र संस्कृतशिक्षकः बहु सम्यक् पाठयति अस्तु मम पुत्र भोजनं करोतु आम् करोमि अस्तु माता मम बहु निद्रा आगच्छति अहं शयनं करोमि ओ शयनं करोतु मम पुत्र शयनं करोतु मम पुत्र तु आलोक विद्यालये गतवान् आम् मम पुत्र तु विद्वान् भविष्यति विद्वान् ओ मम पुत्र किमर्थम् ओ मम पुत्र रुग्णः अस्ति मम पुत्र रुग्णः अस्ति चिकित्सा महोदय आनयतु शीघ्रम् हरि ओम चिकित्सा महोदय मम पुत्रः रुग्णः अस्ति आगच्छामि शीघ्रं मम गृहे आगच्छामि आमाम् ओ मम पुत्र किम् अभवत्
हरि ओम। हरि ओम। संस्कृत महोदय, आम् मम कुतो रुग्णः अस्ति। किं जनः? आम् आम्, अस्तु आगच्छामि। शीघ्रम् आगच्छामि। आगच्छामि। ओम पश्यामि। भवती दूरं भवतु, भवती दूरं भवतु, भवती दूरं भवतु। अहं सम्यक् करोमि, अहं सम्यक् करोमि। नमो नमः महोदय, सुप्रभातम्। नमो नमः, सुप्रभातम्। सर्वेभ्यो नमो नमः। मम नाम साक्षीरथ। एतत् नाटकस्य शिक्षायाम् अस्ति। कोऽपि बालकः आलोकविद्यालये गतवान्। तत्र सर्वे गतिविधिं पश्यन्ति। बालकः गृहं गत्वा रात्रि शयनं पर्यन्तं एवमेव बड़बड़ कुर्वन्ति। हरिओम, सभी को नमो नमः। भावार्थ, हमारे विद्यालय में कोई भी बालक पढ़ता है, उसको इतना अच्छे से पढ़ाया और समझाया जाता है कि वो घर पर जाकर बड़बड़ाता रहता है और रात को सोने के बाद नींद में भी बड़बड़ करता रहता है। धन्यवाद।